ज्योतिर्दत्त ऐन्द्रेण तत्ते ज्योतिर्ज्योतिर्
हि सैलो सैलो हीन्द्रवायो इन्द्रवायो हि सैलो इंद्रवायो इंद्रवायो सैलो सैलो हि सैलो सौर्येण सौर्येण सैलो हि सैलो सौर्येण सैलो सौर्येण सौर्येण सैलो सैलो सौर्येण नमस्मिन् नमस्मिन् सौर्येण सैलो सैलो सौर्येण नमस्मिन् सैलोदामिति सैलो सौर्येण नमस्मिन् नमस्मिन् सौर्येण सौर्येण नमस्मिन् लोके लोके मुस्मिन् सौर्येण सौर्येण नमस्मिन् लोके मुस्मिन् लोके लोके मुस्मिन् मुस्मिन् लोके ज्योतिर् लोके मुस्मिन् नमस्मिन् लोके ज्योतिः लोके ज्योतिर् लोके लोके ज्योतिर्धत्ते धत्ते ज्योतिर्लोके लोके ज्योतिर्धत्ते ज्योतिर्धत्ते धत्ते ज्योतिर्धत्ते ज्योतिष्मन्तो ज्योतिष्मन्तो धत्ते ज्योतिर्धत्ते ज्योतिष्मन्तः ज्योतिष्मन्तो ज्योतिष्मन्तो धत्ते धत्ते ज्योतिष्मन्तोऽस्मै ज्योतिष्मन्तो धत्ते धत्ते ज्योतिष्मन्तोऽस्मै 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 मे ज्योतिष्मन्तो ज्योतिष्मन्तोऽस्मै मे लोका लोका मे मे लोका भवन्ति भवन्ति लोका मे लोका भवन्ति भवन्ति लोका लोका भवन्ति समापत्तिर्यान् समापत्तिर्यान् भवन्ति लोका लोका भवन्ति समापत्तिर्यान् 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 भवन्ति भवन्ति समापत्तिर्यानेनानेनान् समापत्तिर्यान् भवन्ति भवन्ति समापत्तिर्यानेनान् समापत्तिर्यानेनानेनान् समापत्तिर्यान् समापत्तिर्यानेनान् कुरुते कुरुतेनान् समापत्तिर्यान् समापत्तिर्यानेनान् कुरुते समापत्तिर्यानिति समापत्तिर्यानेनान् कुरुते कुरुतेनानेनान् कुरुतेनानेतान् कुरुतेनानेनान् कुरुतेतान् कुरुतेतानेतान् कुरुते कुरुतेतान् वैवा एतान् कुरुते कुरुतेतान् वै एतान् वैवा एतानेतान् वै ग्रहान् ग्रहान् वा एतानेतान् वै ग्रहान् ग्रहान् वै वै ग्रहान् पम्बा विश्ववयसो ग्रहान् वै ग्रहान् पम्बा विश्ववयसो पम्बा विश्ववयसो ग्रहान् ग्रहान् पम्बा विश्ववयसा पवित्रां पवित्रां पम्बा विश्ववयसो ग्रहान् ग्रहान् पम्बा विश्ववयसा पवित्रां पम्बा विश्ववयसा पवित्रां पवित्रां पम्बा विश्ववयसो पवित्रां ताभ्यां पवित्रां पम्बा विश्ववयसो पवित्रां ताभ्यां पम्बा विश्ववयसा इति पम्बा विश्ववयसो पवित्रां ताभ्यां पवित्रां ताभ्यां मे ताभ्यां पवित्रां ताभ्यां मे ताभ्यां मे लोका लोका इमे ताभ्यां मे लोका लोका इमे लोका परान् चो लोका इमे लोका परान् चो लोका लोका परान् चश्च परान् चो लोका लोका परान् चश्च परान् चश्चार्वान् चोर्वान् चश्च परान् चपरान् चश्चार्वान् चार्वान् चोर्वान् चश्च चार्वान् चश्च चार्वान् चश्च चार्वान् चश्च चार्वान् चश्च चार्वान् चोर्वान् चश्च प्रचार्वान् चोर्वान् चश्च विदुषो विदुष एवं विदुष एवमेवं विदुष एकनेते विदुष एवमेवं विदुष एते विदुषो विदुष एते ग्रहा एते विदुषो विदुष एते ग्रहा एते ग्रहा गृह्यन्ते ग्रहा एते ग्रहा गृह्यन्ते ग्रहा गृह्यन्ते ग्रहा गृह्यन्ते प्रगृह्यन्ते ग्रहा गृह्यन्ते प्रगृह्यन्ते प्रास्मास्मै प्रगृह्यन्ते प्रास्मै प्रप्रास्मास्मै प्रप्रास्मास्मै स्मास्मै लोका लोका इमे स्मास्मै लोकाः लोका इमे लोका परान् चो लोका इमे लोका परान् चो लोका लोका परान् चश्च परान्
धार्वाञ्चश्च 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 धार्वाञ्च चोर्वाञ्चश्च भान्ति भान्ति धार्वाञ्च चोर्वाञ्चश्च भान्ति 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 च भान्ति भान्ति भान्ति